हरि ओम श्री गुरुभ्यो नमः। श्री सीता लक्ष्मण भरत शत्रुघ्न समेत श्री रामचंद्र स्वामिने नमः। श्रीमद् वाल्मीकि रामायणं सुंदरकांडं त्रिपञ्चाश सर्ग हनुमत्पुच्छदहनं। तस्य तद्वचनं श्रुत्वा दशग्रीवो महात्मनः देशकालहितं वाक्यं भ्रातरुत्तरमब्रवीत्। सम्यगुक्तं हि भवता दूतवध्या विगर्हिता अवश्यं दुवधा धन्या क्रियतामस्य निग्रह। कपीनं किरलाङ्गुलम् इष्टं भवति भूषणं तजस्य दीप्यतां शीघ्रं तेन दग्धेन गच्छतु। ततः पश्यन्तुमिमं दीनम् अङ्गवैरूप्यकर्षितं समिदज्ञातयः सर्वे बान्धवा ससुहृज्जनाः। आज्ञापयद् राक्षसेन्द्रः पुरं सर्वं ससत्वरं लाङ्गुलेन प्रदीप्तेन रक्षोऽपि परिणीयताम्। तस्य तद्वचनं श्रुत्वा राक्षसा क्रोधमूर्छिताः वेष्टयन्ति स्म लाङ्गूलं जीर्णैः कर्पासकैः फलैः। संवेष्ट्यमाने लाङ्गुले विवर्धदत् महाकविः शुष्कमिन्धनमासाद्य वने शिवकुदासनः। तैलेन परिशिच्याथ ते अग्निं तत्राभ्यपादयन् लाङ्गूलं सम्प्रदीप्तं तु द्रष्टुं तस्य हनुमतः। सहस्ती बालवृद्धाश्च जग्मु प्रीता निशाचराः लाङ्गूलेन प्रदीप्तेन राक्षसां स्थानपातयत्। रोषामर्षपरीतात्मा बालसूर्यसमाननः स भूय सङ्गते क्रूरे राक्षसेर्हरिसत्तमः। निबद्धः कृतवान् वीर तत्कालसदृशीं मदीं कामं खलु न मे शक्ता निबद्धस्याविराक्षसाः। चित्वा पाशन् समुत्पत्य हन्यामः मिमान् पुनः। यदि भर्तृहितार्थाय चरन्नं भर्तृशासनात् बध्नन्त्येते दुरात्मानो न तु मे निष्कृतिकृता। सर्वेषामेव पर्याप्तो राक्षसानामहं युधि किं तु रामस्य प्रीत्यर्थं विषहिष्येऽहमीदृशम्। लङ्काचारयितव्या वै पुनरेव भवेदिति रात्रौ न हि सुदृष्टो मे दुर्गकर्मविधानतः। अवश्यमेव द्रष्टव्या मया लङ्कानिशाक्षये कामं बद्धस्य मे भूयः पुच्छस्योद्दीपनेन च पीडां कुर्वन्तु रक्षांसि न मेऽस्ति मनसः श्रमः। ततस्ते सम्प्रदाकारं सत्यवन्तं महाकविं परिगृह्य योर्हृष्टा राक्षसा कविं जरं शङ्खभेरीनिनादैस्तं घोषयन्तः स्वकर्मभिः राक्षसा क्रूरकर्माण चारयन्ति स्म तां पुरीम्। अन्नीयमानो रक्षोभिर्ययो सुखमरिन्दमः हनुमांश्चारयामास राक्षसानां महापुरीम्। अधा पश्यद्विमानानि विचित्राणि महाकविः सम्प्रदान् भूमिभागांश्च सुविभक्ताश्च चत्वरान् वीथीश्च गृहसम्भादाः कवि शृङ्गाडकान् च तथा रथोपरपथ्याश्च तथैव गृहकान्दरान् गृहांश्च मेघसङ्काशान् ददर्शा पवनात्मजः। चत्वरेषु चतुष्केषु राजमार्गे तथैव च घोषयन्ति कविं सर्वे चार इत्येव राक्षसाः। श्रीबालवृद्धा निर्जग्मुस्तत्र तत्र कुतूहलात् तं प्रदीपितलाङ्गूलं हनुमन्तं दिदृक्षवः। दीप्यमाने ततस्तस्य लाङ्गूलाग्रे हनूमदः राक्षस्यस्ताविरूपाक्ष्यः संसोद्देव्यास्ततः प्रियम्।
यष्टया कृतसंवादा सीदे ताम्रमुखः कविः लाङ्गूलेन प्रदीप्तेन स एष परिणीयते। श्रुत्वा तद्वचनं क्रूरमात्मापहरणोपमं वैदेही शोकसन्दप्ता उदासनमुपागमत्। मङ्गलाभिमुखी तस्य सा तदासीन्महाकवे उपदस्ते विशालाक्षी प्रयदा हव्यवाहनं यद्यस्ति परिशुश्रूषा यद्यस्ति चरितं तपः यदि चास्त्येकपत्नीत्वं क्षीतो भव हनुमदः यदि किञ्चिदनुक्रोशः तस्य मय्यस्ति धीमदः यदि वा भाग्यशेषो मे क्षीतो भव हनुमदः यदि मां वृत्तसम्पन्नां तत्समागमलालसां स विजानाति धर्मात्मा शीतो भव हनुमदः यदि मां तारेदार्यः सुग्रीवा सत्यसङ्गरः अस्मात् दुःखान्महाबाहो शीतो भव हनुमदः ततस्तीक्ष्णार्चिरव्यग्रा प्रदक्षिणशिखो नलः जज्ज्वाल मृगशावाक्ष्य संसन्निव शिवं कवें हनुमज्जनकश्चापि पुच्छानलयुधो निलः भवो स्वास्थ्यकरो दिव्या प्रालेयानिलशीतलः दह्यमाने च लाङ्गूले चिन्तयामास वानरः प्रदीप्तोऽग्निरयं कस्मान् न मां दहति सर्वदः दृश्यते च महाज्वालः करोति न च मे रुजं शिशिरस्यैव सम्पादो लाङ्गूलाग्रे प्रतिष्ठितः अथवा तदिदं व्यक्तं यद्दृष्टं बलवदामया रामप्रभावादाश्चर्यं पर्वदासरितं पदो इति तावत्समुद्रस्य मैनाकस्य च धीमतः रामार्थं सम्भ्रमस्ताद् किमग्निर्न करिष्यति सीतायाश्च नु नृशंस्येन तेजसा राघवस्य च पीडुश्च मम सख्येन न मां दहति पावकः भूयश्च चिन्तयामास मुहूर्तं कविकुञ्जरः उत्पपादाथ वेगेन ननाथ च महाकविः पुरद्वारं ततः श्रीमान् शैलशृङ्गमिवोन्नतं विभक्तरक्षसंभादम् आससादा अनिरात्मजः स भूत्वा शैलसङ्काशः क्षणेन पुनरात्मवान् ह्रस्वतां परमां प्राप्तो बन्धनान्यवसादयत् विमुक्तश्चाभवत् श्रीमान् पुनः पर्वतसन्निभः वीक्षमाणश्च ददृशे परिघं तोरणाश्रितं सदं गृह्य महाबाहु कालायसपरिष्कृतं रक्षिणस्तान् पुनः सर्वान् सूदयामास मारुतिः सदान्निहत्वा रणचण्डविक्रमः समीक्षमाणा पुनरेव रङ्गां प्रदीप्तलाङ्गूलकृतार्चिमाली प्रकाशतादित्य इवार्चिमाली इति श्रीमद्रामायणे सुन्दरकाण्डे 53 सर्गः। हरे राम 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 हरे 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 कृष्ण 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 हरे हरे सर्वं श्रीकृष्णार्पणमस्तु।